श्री गुरुभ्यो नमः। परिभाषेन्दुशेखर ग्रंथे दशम परिभाषा कार्यम् अनुभवन् हि कार्यी निमित्ततया न आश्रीयते इति परिभाषा। अवतारिका ननु अध्येता शयिता इत्यादौ इङ् शीङोः ङित्वात् गुणनिषेधः स्यात् अतः आह इति अवतारिका। अध्येता इति एकं रूपं, तद्वत् शयिता इति एकं रूपम्। अधि इति उपसर्गपूर्वक इङ् धातुः, इङ् अध्ययने इति धातुः, परत्र तृच् प्रत्ययः। अधि इङ् तृच्, ङकारस्य हलन्त्यम् इत्संज्ञा लोपः, तृच् चकारस्य हलन्त्यम् इत्संज्ञा लोपः। अधि इ तृ इति भवति। तृ इति सार्वधातुकप्रत्ययः, आर्धधातुकप्रत्ययः, न तु सार्वधातुकम्, आर्धधातुकप्रत्ययः। अतः सार्वधातुक आर्धधातुकयोः इति सूत्रेण अधि इ इत्यत्र इकारस्य गुणः भवति। तर्हि अधि ये तृ, इदानीं तावत् अधि ये इत्यनयोः यण् सन्धिः अध्येतृ, अध्येतृ शब्दः अध्येता अध्येतारौ इत्येवं रीत्या गच्छति। एवमेव शयिता इत्यत्र शीङ् स्वप्ने इति धातुः, स एव तृच् प्रत्ययः। तत्र किं भवति, इडागमः भवति। शीङ् ङकारस्य पूर्ववत् इत्संज्ञा लोपः, तृच् इत्यत्रापि चकारस्य लोपः, शी तृ इति भवति। इदानीं तस्य इडागमः, तर्हि इट् तृ इति भवति। इडागमे टकारस्य इत्संज्ञा लोपः, अधि शी इतृ इति भवति, शी इतृ इति भवति। इदानीम् इडागमविशिष्ट तृ इति तृच् प्रत्ययः आर्धधातुकसंज्ञकः इति कारणात् पूर्वमुक्तवत् सार्वधातुक आर्धधातुकयोः इति गुणे कृते शी इत्यत्र ईकारस्य गुणे शे इति भवति, शे इतृ। इदानीं किं भवति, शे इति एकारस्य एचोयवायावः इति अयादेशः, शयु इतृ शयितृ इति रूपं भवति। एतावत्पर्यन्तं क्लेशः नास्ति। इदानीं कः प्रश्नः इत्युक्ते, किङिति च इति एकं सूत्रं विद्यते। तच्च सूत्रं गुणवृद्धिनिषेधसूत्रं। कः अर्थः, सामान्यतया किङिति इति किति ङिति च प्रत्यये, प्रत्यये इति मास्तु, किङिति किति ङिति च इति अर्थः। किं विधीयते इत्युक्ते, वृद्धिरादेच् अदेङ् गुणः युको गुणवृद्धि न धातु लोपे आर्धधातुके किङिति च इति अस्ति। एवञ्च तस्मात् न गुणवृद्धि इति एतत् सर्वम् अनुवर्तते। अयमर्थः सूत्रस्य, कित् अथवा ङित् यदि स्यात् तर्हि तदानीं गुणः अथवा वृद्धिः न भवति इति सूत्रस्य अर्थः। इदानीम् एवमेव वक्तव्यं सूत्रस्य अर्थः। तदा ग्रन्थेषु तावत् सिद्धान्त अर्थः एव प्रदर्शितः विद्यते, परन्तु इदानीम् एवम् अस्माभिः सूत्रस्य अर्थः स्वीकर्तव्यः। किङिति इति किति ङिति, यः कोऽपि यदि कित् स्यात् अथवा यः कोऽपि यदि ङित् स्यात् तदानीं गुणः अथवा वृद्धिः न भवति इति सूत्रस्य अर्थः। तर्हि अत्र पश्यतु, अधि इङ् तृ इति विद्यते किल, तृच् प्रत्ययः सार्वधातुकसंज्ञकः इति कारणात्, आर्धधातुकसंज्ञकः इति कारणात् अधि इ इत्यत्र इकारस्य गुणः प्राप्तः, परन्तु इङ् इति सः धातुः ङित् विद्यते, ङकारः इत्। एवञ्च धातुः ङित् विद्यते इति कारणात् किङिति च इति सूत्रेण गुणनिषेधः स्यात्। आक्षेपः, यदि गुणे निषेधः
तर्हि अधि इ तृ इत्यत्र गुणः न भवति। यदि न गुणः तर्हि अधि ये तृ अथवा तदनन्तरम् अयादेशः अधि अधि इ तृ तदनन्तरं किम् अधि इ गुणः अधि ये तृ अध्येतृ इति अत्र। शयिता इत्यत्र तावत् गुणः एव न भवति। यदि गुणः न भवति तर्हि शे इतृ शय् इतृ इति एतत् सर्वं कथं भवति? प्रथमं गुणे कृते एव तत्र यण् अत्र अयादेशः इति एतत् सर्वं भवति। शयिता इत्यत्र अध्येता इत्यत्र यण्, शयिता इत्यत्र अयादेशः एतत् सर्वं भवति। गुणः एव न भवति भोः। किं कारणम् इत्युक्ते उभयत्र धातुद्वयमपि ङित् विद्यते। किङिति च इति सूत्रस्य किति ङिति सति इति स्वीकुर्मः। किति ङिति च सति गुणः अथवा वृद्धिः न भवति इति विद्यते। एवञ्च धातुद्वयमपि ङित् विद्यते इति कारणात् गुणः न भवति इति तत्र प्रश्नः। यदि गुणः न भवति तर्हि रूपं न सिद्ध्यति किल। परन्तु अस्माकं रूपं साधनीयम्। अतः किं कर्तव्यम् इत्युक्ते अत एव इयं परिभाषा आरभ्यते। ननु अध्येता शयिता इत्यादौ यङ् शीङोः ङित्वात् गुणनिषेधः स्यात्। अतः गुणनिषेधस्य बाधनार्थम् आह वदति किमिति कार्यम् अनुभवन् हि कार्यी निमित्ततया नाश्रीयते इति परिभाषा। अयमर्थः कार्यी कार्यी इत्युक्ते कार्यम् अस्य अस्ति इति कार्यी। कार्यं नाम विधेयं। विधेयं यस्य स्थाने भवति यमुद्दिश्य विधेयं प्रवर्तते तस्य किं नाम? कार्यी इति नाम। इत्युक्ते कार्य तत्र उद्देश्यभूतः अथवा स्थानीभूतः इत्यर्थः। किं कारणम् इत्युक्ते उद्देश्यम् अथवा स्थानी एव किं करोति? तत्र विधेयं तावत् अनुभवति। अतः कार्ये इति शब्देन उद्देश्यं गृह्यते, स्थानी गृह्यते। कार्यम् अनुभवन् इत्युक्ते एकम् उद्देश्यं स्वकीयविधेयम् अनुभवन् अस्ति, अनुभवत् अस्ति। इत्युक्ते विधेयं किञ्चित् उद्देश्यस्य स्थाने प्रवृत्तं, साक्षात् तस्य एव उद्देश्यस्य स्थाने विधेयं प्रवृत्तं, तादृश विधेयम् अनुभवन् यत् उद्देश्यं विद्यते तत् उद्देश्यं निमित्तं न भवति। इत्युक्ते व्याकरणशास्त्रे विधेयम् उद्देश्यं निमित्तम् इति एतत् त्रयम् अतीव सुप्रसिद्धं मुख्यमपि विद्यते। अयम् अभिप्रायः यदि एकः वर्णः अथवा यत्किञ्चित् एकस्मिन् सूत्रे उद्देश्यत्वेन आश्रीयते तर्हि तदेव तस्मिन् सूत्रे तदेव कार्यं प्रति, तदेव विधेयं प्रति निमित्तं न भवति। एवं च एकमेव एकं कार्यं प्रति, एकं विधेयं प्रति एकमेव उद्देश्यं तदेव निमित्तम् इति न भवति। कार्यम् अनुभवन्, विधेयम् अनुभवन् हि कार्यी नाम उद्देश्यम् अथवा स्थानी निमित्ततया, निमित्तत्वेन न आश्रीयते। एवम् आश्रयणं न कर्तव्यम् इति परिभाषायाः अर्थः। तर्हि अत्र पुनः पश्यतु। इदानीं शी तृ, शयिता इत्यत्र शी तृ इति विद्यते। विधेयः कः? गुणः विधेयः। गुणः कस्य, कम् उद्दिश्य, किमुद्दिश्य गुणः प्रवर्तते इत्युक्ते शी इति इकारान्तम् अङ्गम्, इकारान्तम् अङ्गम् इत्युक्ते शी इति, तत् उद्दिश्य एव कः प्रवर्तते? गुणः प्रवर्तते। तर्हि कार्यं किं? गुणः। कार्यी कः इत्युक्ते शी इति धातुः एव कार्यी।
तस्मिन् धातौ एव किमस्ति ङित्वम् इति विद्यते। शीङ् इत्यत्र ङ इत्यस्य सः ङित् तस्य भावः ङित्वम् इति। ङित्वं कुत्र अस्ति? शी इति धातौ एव विद्यते। एवञ्च स एव धातुः कार्यम् अनुभवन् गुणकार्यम् अनुभवन् निमित्तं किङिति च इति सूत्रे गुणस्य निषेधार्थं निमित्तं न भवति। स एव उद्देश्यभूतः स एव निमित्तभूतः इति न भवति। अतः कार्यम् अनुभवन् गुणरूपं कार्यम् अनुभवन् कार्यी नाम शीङ् इति धातुः शीङ् इकारान्तम् अङ्गं निमित्ततया निमित्तत्वेन इत्युक्ते ङित्वेन नाश्रीयते। एवं च यद्यपि तत्र ङित्वम् इति निमित्तं विद्यते तथापि तत् निमित्तम् उपकारकं न भवति। किमर्थं? गुणनिषेधार्थम् उपकारकं न भवति। किं कारणं? गुणम् अनुभवन् अस्ति सः, तत् उद्देश्यं गुणम् अनुभवन् अस्ति इति कारणात् कार्ये निमित्तं न भवति इति परिभाषायाः अर्थः। एवमेव अध्येता इत्यत्रापि अधि एङ् तृच् इति विद्यते। तत्रापि सार्वधातुक अर्धधातुकयोः इगन्तस्य अङ्गस्य गुणः इति इ इत्यस्य गुणः प्राप्तः। तर्हि गुणः विधेयभूतः। गुणस्य उद्देश्यं किम् इत्युक्ते एङ् अध्ययने इति इ धातुः कार्यम् अनुभवन् गुणरूपकार्यम् अनुभवन् कार्ये इ इति धातुः इङ् धातुः निमित्तत्वेन ङित्वेन नाश्रीयते। यद्यपि तत्र ङित्वं समवेतं विद्यते, समवेतं ङित्वं न आश्रयणीयं, तत् ङित्वम् आश्रित्य गुणनिषेधः न कर्तव्यः। एवञ्च किमायातं प्रकृते गुणनिषेधः न भवति, गुणः भवत्येव। तर्हि एतत् रूपद्वयं सिद्ध्यति। एवञ्च एतादृशरूपसिद्धये अस्माकम् इयं परिभाषा आवश्यकी। कार्यम् अनुभवन् हि कार्ये निमित्ततया न आश्रीयते भवतु। इयं परिभाषा प्राचीनव्याकरणग्रन्थेषु अस्ति इत्युक्ते पाणिनिः एनां परिभाषाम् अङ्गीकरोति इत्यत्र किं ज्ञापकम् इति पृच्छति। वदति निर्देशः एव ज्ञापकः। निर्देशः नाम सूत्रेषु यदि किमपि पदम् उच्चरितं स्यात्, पदम् उच्चरितं न तु अर्थविषये चिन्ता नास्ति। यदि एकं पदम् उच्चरितं स्यात्, उच्चरितमेव पदम् अस्माकं कदाचित् ज्ञापकं भवति, तस्य निर्देशः इति नाम। निर्देशः इति नाम। पश्यन्तु, स्थण्डिलात् शयितरि व्रते इति एकं सूत्रं। तस्मिन् सूत्रे पाणिनिः शयितरी इति वदति। शयितरी इति एतत् किं? शयितृ इति शब्दस्य सप्तम्यन्तम् एकवचनं रूपं, सप्तमी एकवचनान्तं रूपं। तर्हि शयितृ इति शब्दः पाणिनिना आदृतः, उच्चरितः, स्वीकृतः। शयितृ इति शब्दः कदा भवति इत्युक्ते शीतृ इत्यत्र गुणे कृते, शेतृ इति गुणे कृते, तदनन्तरम् अयादेशे कृते एव इडागमे शयितृ इति रूपं सिद्ध्यति। तर्हि शयितृ इति गुणविशिष्टं रूपं पाणिनिः उच्चरति इत्युक्ते गुणः साधुः इति तस्य अभिप्रायः। तर्हि गुणः यदि साधुः, गुणः यदि स्यात्, तर्हि गुणनिषेधः न स्यात्। गुणनिषेधः कुत्र अस्ति इत्युक्ते गुणनिषेधस्य प्राप्तिः विद्यते वा इति पृष्टे शीङ् इत्यत्र ङित्वं विद्यते। तत् ङित्वं यदि आश्रीयते तर्हि किङिति च इति सूत्रेण गुणनिषेधः एव स्यात्। यदि गुणनिषेधः तर्हि गुणः न, यदि गुणः न तर्हि शयितृ इति उच्चारणं न सम्भवति। परन्तु पाणिनिः उच्चारयति इति कारणात् तत्र किं गुणः आगतः, एवञ्च गुणनिषेधः नागतः। यदि गुणनिषेधः नागतः, गुणनिषेधः नागच्छति इति कथनार्थम् इयं परिभाषा आवश्यकी। एवञ्च कार्यमनुभवं हि कार्ये निमित्ततया नाश्रीयते इति एका परिभाषा अस्ति। तया परिभाषया यः कार्यम् अनुभवन् अस्ति सः निमित्तं न भवति इति निमित्तत्वं निषिद्धम् इति कारणात् शी इत्यत्र गुणः अवश्यं भवति। अतः तया परिभाषया गुणनिषेधः, गुणनिषेधस्य अप्रवृत्तिः भवति। इत्युक्ते ङित्वस्य निमित्तत्वं न भवति,
इति हेतोः पाणिनिः निर्भयं किं वदति स्थण्डिलात् छयितरि इति निर्दिशति स एव निर्देशः अस्माकं ज्ञापकः भवति एवम् एका परिभाषा अस्ति इति स्थण्डिलात् छयितरि व्रते इति निर्देशः अस्याः ज्ञापकः भवतु यदि इयं परिभाषा स्वीक्रियते तर्हि को वा लाभः इत्युक्ते लाभः अस्ति ऊर्नु न विशति इत्यादि सिद्धये कार्यम् अनुभवन् इति अस्यां परिभाषायां कार्यम् अनुभवन् हि कार्ये निमित्ततया नाश्रीयते इति विद्यते किल तत्र कार्यम् अनुभवन् हि इति एते अंशाः किमर्थं कार्ये निमित्ततया नाश्रीयते इति एतावता अलम् कार्ये नाम कः यस्य कार्यम् अस्ति सः कार्यी कस्य कार्यं भवति उद्देश्यं प्रत्येव कार्यम् अर्थात् विधेयं प्रवर्तते अतः कार्ये इत्युक्ते एव सः कार्यम् अनुभवन् एव अस्ति इति ज्ञातुं शक्नुमः किल कार्ये एव कार्यम् अनुभवति अतः किमर्थं कार्यम् अनुभवन् सन् इति तस्य दलस्य आवश्यकता का इति पृच्छति ननु आवश्यकता विद्यते इति वदति किं कारणम् इत्युक्ते व्याकरणशास्त्रे प्रकृतेपि पश्यन्तु तत्र इगन्तस्य अङ्गस्य गुणः इति सामान्यतया इगन्तम् अङ्गमेव उद्देश्यं भवति शीङ् स्वप्ने इति शयितृ इत्यत्र शी इति सम्पूर्णं श इ इति मिलित्वा एव इगन्तम् अङ्गं तदेव वस्तुतः उद्देश्यं भवति प्रथमं तदनन्तरं वयं किं कुर्मः अलोन्त्यस्य इत्यनेन शी इत्यत्र ईकारस्य स्थाने एव गुणः इति कुर्मः अतः सामान्य उद्देश्यं किम् इत्युक्ते शी इति इगन्तम् अङ्गं विशेषेण उद्देश्यं किम् इत्युक्ते तत्र विद्यमान ईकारः तर्हि कार्यम् अनुभवन् कार्यीकः इत्युक्ते ईकारः एव सम्पूर्णतया कार्ये सामान्यतया कार्ये इत्युक्ते शी इति सम्पूर्णः एवं तत्र भेदः अस्ति तद्वदेव अन्यत्रापि भवति ऊर्नु न विशति इति एकम् उदाहरति ऊर्नुन्य आच्छादने इति धातुः तस्मात् धातोः परत्र सन् प्रत्ययः ऊर्नुन्य ञकारस्य हलन्त्यमित्संज्ञा लोपः ऊर्नु तदनन्तरं सन् प्रत्ययः भवति तस्य इडागमे कृते ईसन् सन् इत्यत्र नकारस्य लोपे ईसा इति भवति किम् इदानीम् ऊर्नु ईसा इति विद्यते किल संज्ञोः इति सूत्रं तत्र सम्पूर्णस्य सन्नन्तस्य द्वित्वं भवति सन्नन्तम् इति किम् एतत् इत्युक्ते ऊर्नु ईसा इति विद्यते सम्पूर्णस्य द्वित्वं भवति वा इति चेत् तदानीं वदति अजादेर्द्वितीयस्य नन्द्राः संयोगात् इति सूत्रं विद्यते यदि धातुः अजादिः विद्यते प्रथमं तावत् धातोः प्रथमस्य एकाचः द्वित्वं प्रथमसूत्रेण धातु विद्यमानः यः प्रथमः एकाच् समुदायः विद्यते तस्य एव द्वित्वं विहितं तदनन्तरं तावत् अजादेर्द्वितीयस्य इति तदनन्तरं किम् उक्तं यदि धातुः अजादिः स्यात् तर्हि प्रथमस्य एकाचः न द्वित्वम् अपि तु द्वितीयस्य एकाचः एव द्वित्वम् तदनन्तरं तत्रापि संयोगस्य आदौ यदि रेफः स्यात् तर्हि तस्यापि द्वित्वं न भवति इत्यपि उक्तं पश्यन्तु ऊर्नु इति विद्यते किल ऊ इति अच् एवञ्च धातुः अजादिः तस्य न भवति प्रथम एकाचः द्वित्वं न भवति द्वितीय एकाच् कः इत्युक्ते इर्नु इति इर्नु इत्यत्र रेफः नकारः इति संयोगः अस्ति तत्र संयोगस्य आदौ कः अस्ति रेफः अस्ति इति कारणात् तस्यापि द्वित्वं न भवति तर्हि केवलं नु इत्यस्य द्वित्वम् ऊर् नु इत्यस्य द्वित्वे नु ऊरु नूनु इसा इति भवति तदनन्तरं तत्र नु इति द्वितीयः नु विद्यते किल परत्र इसा इति विद्यते कः आर्धधातुकं विद्यते इति कारणात् ऊर्नुनु इत्यत्र नकारोत्तर उकारस्य गुणे कृते ऊर्नुनो इति भवति तदनन्तरं ईसा इति अच् विद्यते इति कारणात् ओकारस्य अवादेशे ऊर्नुनव् इसा ऊर्नुनविसा इति भवति ऊर्नु इति आदौ नु विद्यते किल तत्र नकारः विद्यते किल
तस्य तावत् णत्वं भवति, तेन ऊर्णु ऊर्णु नविस इति भवति। सनाद्यन्ता धातवः इति ऊर्णु नविस इति इदानीं धातुः, तदनन्तरं तिप् प्रत्यये कृते ऊर्णु नविशति इति भवति, ऊर्णु नविशति इति भवति। इदानीं ऊर्णु नविशति इत्यादि सिद्धये कार्यम् अनुभवन् इति, अत्र हि द्विर्वचनेचि इति नुशब्दस्य द्वित्वम्, अन्यथा संज्ञोः इत्यस्य षष्ट्यन्तत्वात् सन्नन्तस्य कार्यत्वेन इसः द्वित्वनिमित्तत्व अभावात्। मया किमुक्तम्, इदानीं संज्ञोः इति सूत्रेण सामान्यतया संज्ञोः इति सूत्रे तत्र संज्ञोः इति सप्तम्यन्तत्वेन तत्पदं न अङ्गीकृतम्, अपि तु षष्ठ्यन्तत्वेन एव संज्ञोः इति अङ्गीकृतम्। तर्हि सन्नन्तस्य द्वित्वम् इत्युक्ते सामान्यतया ऊर्णु नविस इति तस्य एव द्वित्वं प्रथमं प्रवृत्तं। तदनन्तरं किं कृतं, एतानि सूत्राणि मया उक्तानि किल, अजादेर्द्वितीयस्य, तदनन्तरं नन्द्रसंयोगादयः इत्येतैः किं कृतं, नु इति तस्य एव द्वित्वं, नु इति तस्य यदा द्वित्वं तदानीम् इस इति विद्यते किल, सः निमित्तं भवति, सः भागः। पुनः वदामि, ऊर्णु इस इत्यवस्थायां सामान्यतया संज्ञोः इति सूत्रेण द्वित्वं विहितं, तर्हि तस्याम् अवस्थायां द्वित्वं प्रति कार्यी कः इत्युक्ते ऊर्णु इस इति सम्पूर्णः एव। तदनन्तरं नन्द्रासंयोगादयः अजादे द्वितीयस्य इत्येतैः किं कृतं, इस इत्येतस्मिन् परे नु इति तदेव कार्यम् अनुभवन् कार्यी भवति। इत्युक्ते द्वित्वरूपं कार्यं कस्य स्थाने भवति इत्युक्ते सम्पूर्णस्य ऊर्णु इस इति सम्पूर्णस्य स्थाने न, नु इत्यस्य एव स्थाने भवति। तर्हि सामान्यतया कार्यी कः इति पृष्टे ऊर्णु इस इति सम्पूर्णः अपि कार्यी, कार्यम् अनुभवन् कार्यी कः इति पृष्टे नु इति एतत् किं भवति, कार्यी भवति। एवं भेदः अस्ति। परिभाषायां किम् उक्तं, सर्वः अपि कार्यी निमित्तं न भवति, कोऽपि कार्यी भवतु, सः सर्वोऽपि कार्यी निमित्तं न भवति इति न उक्तं। यः कार्यी कार्यम् अनुभवन् अस्ति स एव कार्यी निमित्तं न भवति इत्येव परिभाषायाः अर्थः। प्रकृते कः प्रश्नः प्रथमम् आगतः, ऊर्णु इस इत्यवस्थायां सम्पूर्णः एव कार्यी विद्यते, एवञ्च सम्पूर्णस्य कार्यत्वात् सम्पूर्णस्य निमित्तत्वं न भवति, परन्तु ऊर्णु इस इत्यत्र नु इत्यस्य यदा वयं द्वित्वं कुर्मः तदानीम् इस इत्येतत् निमित्तं भवति। तत् कथं सङ्गच्छते, कार्यम् अनुभवन् हि कार्ये निमित्ततया नाश्रीयते इति इस इत्यस्य निमित्तत्वं न घटते किल। यदि इस इत्यस्य निमित्तत्वं नास्ति तर्हि नु इत्यस्य द्वित्वं न भवति। यदि नु इत्यस्य द्वित्वं न भवति ऊर्णु न विशति इति रूपं न सिद्ध्यति किल इति पृच्छति। तदानीं वदति, सत्यं सामान्यतया कार्यी इत्युक्ते इस एव कार्यी, परन्तु कार्यम् अनुभवन् कार्यी इत्युक्ते तत्र ऊर्णु इस इति बहूनां मध्ये विशेषेण कं प्रति अथवा किं प्रति द्वित्वम् आगच्छति इत्युक्ते नु इत्येतत् प्रत्येव विद्यते। एवञ्च तत्र उभयोः भेदः अस्ति। इस इति तावत् सामान्यकार्यी विद्यते, नु इति तावत् कार्यम् अनुभवन् कार्यी विद्यते। कार्यम् अनुभवन् यः कार्यी विद्यते स एव निमित्तं न भवति इति निषेधः क्रियते इति कारणात् इस इत्यस्य कार्यम् अनुभवन् कार्यी इति इस न भवति। इस इत्यस्य कार्यम् अनुभवत् कार्यित्वं नास्ति इति कारणात् तस्य निमित्तत्वं भवत्येव। एवञ्च ऊर्णु इस इति अवस्थायाम् इस इत्यस्य कार्यित्वं तस्य निमित्तत्वमपि भवति। नु इत्यस्य कार्यम् अनुभवन् नु इति कार्यम् अनुभवन् कार्ये भवति इति भेदः अस्ति। अतः तत् रूपं सिद्ध्यत्येव। ऊर्णु न विशति इत्यादि सिद्धये कार्यम् अनुभवन् इति
अत्र हि द्विर्वचनेचि इति नुशब्दस्य द्वित्वं नु इत्यस्य द्वित्वं कथं द्विर्वचनेचि इति तेन सूत्रेण भवति। अन्यथा संज्ञोः तत् किमर्थं भवति इति महान् विचारः। अन्यथा संज्ञोः इति षष्ठ्यन्तत्वात् सन्नन्तस्य कार्यत्वेन ईसः द्वित्वनिमित्तत्व अभावात् तत्प्रवृत्तिः न स्यात्। एवम् एकः विषयः समाप्तः। तदनन्तरं नागेशः स्वाभिप्रायं वदति, वस्तुतः समवायिकारणनिमित्तकारणयोः भेदस्य सकललोकतन्त्रप्रसिद्धतया वस्तुतः कारणं कारणम् इत्युक्ते समवायिकारणम् अन्यत् निमित्तकारणम् अन्यत् इति सर्वे जानन्ति। सर्वेषु तन्त्रेषु प्रसिद्धमेतत्। यत् समवेतं कार्यम् उत्पद्यते तत् समवायिकारणम् इति उच्यते। अतः समवायिकारणम् अन्यत् निमित्तकारणम् अन्यत् एवं सर्वेषां ज्ञानं विद्यते। एवञ्च यत् समवायिकारणं विद्यते तत् निमित्तकारणं न भवति, यत् निमित्तं भवति तत् समवायिकारणं न भवति इति उभयोः भेदः सकलशास्त्रप्रसिद्धः इति कारणात् समवायिकारणमेव निमित्तत्वेन नाश्रीयते इति कारणात् समवायिकारणस्य निमित्तत्वं तावत् निमित्तत्वस्य प्राप्तिरेव नास्ति। अतः कार्यम् अनुभवन् हि कार्यी निमित्ततया नाश्रीयते इति निषेधस्य आवश्यकता नास्ति। कार्यम् अनुभवन् यः कार्यी अस्ति सः निमित्तं न भवति। निमित्तं तावत् अन्यत् कार्यी तावत् अन्यः इति सर्वेषां ज्ञानं विद्यते इति कारणात् परिभाषाकथन अनन्तरमेव एतादृशज्ञानं भवति, एतादृशनिषेधः भवति इति आवश्यकता नास्ति इति वदति। वस्तुतः समवायिकारणनिमित्तकारणयोः भेदस्य सकललोकप्रसिद्धत्वात् सकलतन्त्रप्रसिद्धत्वात् सकललोकतन्त्रप्रसिद्धतया तस्य इत्युक्ते तस्य समवायिकारणस्य समवायिकारणं नाम किम् इत्युक्ते कार्यम् अनुभवन् यः कार्यी विद्यते सः एव कथं वक्तव्यः समवायिकारणम् इति वक्तव्यः। किं प्रति कार्यं प्रति सः समवायिकारणमिति। एवञ्च तस्य कार्यम् अनुभवन् यः कार्यी विद्यते तस्य कार्यिणः तत्त्वेन इत्युक्ते निमित्तत्वेन आश्रयण अभावेन आश्रयणं न भवति, न एषा ज्ञापकसाध्या। एवञ्च स्थण्डिलाच्छयितरिव्रते इति सूत्रे शयितरि इति निर्देशं कृत्वा एव पाणिनिः येनां परिभाषां ज्ञापयेत् इति आवश्यकता एव नास्ति। सर्वोऽपि लोकः जानाति। ज्ञातस्य विषयस्य ज्ञापनं तावत् व्यर्थं किल। अतः तत्सूत्रं ज्ञापकं तत्सूत्रं तत्र तस्मिन् सूत्रे शयितरि इति निर्देशः ज्ञापकः इति कथनं तावत् उचितं नास्ति। न एषा ज्ञापकसाध्या। अत एव हि प्रयुक्तः अयं विषयः प्रसिद्धः इति कारणादेव परिभाषायां हि कार्यमनुभवन् हि नाम प्रसिद्धिं द्योतयति। स हि तत्त्वेन अनाश्रयणे हेतोः प्रसिद्धत्वं ज्ञापयति। किमर्थं कार्यमनुभवन् कार्यी निमित्तत्वेन किमर्थं नाश्रीयते इत्युक्ते उभयोः भेदस्य विद्यमानत्वात्। उभयोः भेदः यतः लोकप्रसिद्धः हि यतः लोकप्रसिद्धः अतः कार्यमनुभवन् कार्यी निमित्तं न भवति इति। द्विर्वचनेचि इति सूत्रे भाष्ये एषा ध्वनिता इति सूत्रस्य भाष्ये तावत् इयं परिभाषा स्पष्टा अस्ति इति। एतावता कार्यम् अनुभवन् हि कार्यी निमित्ततया नाश्रीयते इति परिभाषा पाठिता। श्रीगुरुभ्यो नमः।